ஓம் நமோ நாராயணாய நமக ஸ்ரீமன் நாராயணியம் எழுபதாவது தசகம் சுதர்சன சாப விமோச்சனம் யோகமாயை ராகம் எதிர்ப்பிரசாகுலம் ரமித வல்லபே வல்லவா கதாபிபுரம் அம்பிகா சமிதுர் அம்பிகா காரணனே சமம் பவதாசமம் நிசி நிசேவிய திவ்யோற்சவம் सुगन् सुसुबुरतुरसी प्रजभमुग्रनागस्तदा समुन्मुखमधोल्मुखै प्रभिगदेभिदस्मिन् बलात् अमुञ्जदि भवद्भदे बागीरिदै बागी तदा कलुभदा भवान् समुभगं यभत्सदं बभौ स स निजां तनुं सुदर्शनधरप्रभो ननु सुदर्शनाख्यो स्म्यकं मुनीन्ति वसितबाकसं दैक मां दियदुर्वगा वाकसं भवत्पदसमर्पणात् अमलदां कदोस्मी इत्यसौ सुध्वन् तुदुवन्निजपदं ययौ व्रजपदं जको बामुदा पदाभि खलु सीरिना विगरदिद्वै स्त्रीजनैः జదన జానుగ సకి సూడోబలా మదిత్రు మనుద సద ముక్తనం సురోజిత శిరోమణీ కలహృదే సదస్యా దా దిను సుజనైకీ సగవనే సులీబరం మనోభవం నోకరం ససిదవేణునాదామృదం भवन्द मम रीतरु ममृदभारनादायिनं विचिन्त्य किमु नालवन्दरगदाभिदा गोभिगा भोजराजमृदगस्वदकस्य कष्टदुष्टबदृष्टि प्रदिष्ट निष्ठुराकृधिरभष्टु निर्नादक स्म भवदे साह्वरोद जगदी धृधिकारी मूर्तिमेषं प्रददानकङ्क्तिमासु परिपूर्ण्यपशुनां सन्दसानिधिमवाभवन्दं तुङ्गच्छृङ्गमुगमास्वभ्यन्दं संक्रुगैय्यरभसादभ्यन्तं भद्ररूपमयि दैत्यमभद्रं मर्तयन्नमदयस्रलोकम् चित्रमध्यभगवन् वृषगादात् सुस्थिराजनिवृष्टिध्रुव्यां वर्तदेशवृषसेदसि भूयां मोदयित्यैश्वम् औषगानि परिदावधूरं वीष्यदामय मिघोष बिभेदी इत्थमत्त इत्थमातकिधैष गोबैः